శకం 19 ప్రాచేతస్సుల కథ. మొదటి శ్లోకం. పృథోస్తు నప్తా పృథుధర్మ కర్మటః పృథోస్తు నప్తా పృథుధర్మ కర్మటః ప్రాచీన బర్హిర్యువతౌ సతద్రుతౌ ప్రాచీన బర్హిర్యువతౌ సతద్రుతౌ ప్రచేతసో నామ సుచేతసః సుతాః ప్రచేతసో నామ సుచేతసః సుతాః అజీజనత్వత్కరుణాంకురానివ అజీజనత్వత్కరుణాంకురానివ పృథోస్తు నప్తా పృథుధర్మకర్మటः ప్రాచీనబర్హిర్యువతౌ సతద్రుతౌ ప్రచేతసో నామ సుచేతసః సుతాః అజీజనత్వత్కరుణాంకురానివ. పితుః శుశ్రూషా నిరతస్య శాసనాద్ పితుః శుశ్రూషా నిరతస్య శాసనాద్ భవత్తపస్యాభిరతా దశాపి తే భవత్తపస్యాభిరతా దశాపి తే పయోనిధిం పశ్చిమమేత్య తత్తటే పయోనిధిం పశ్చిమమేత్య తత్తటే సరోవరం సందదృశుర్మనోహరం సరోవరం సందదృశుర్మనోహరం పితుః శుశ్రూషా నిరతస్య శాసనాద్ భవత్తపస్యాభిరతా దశాపి తే పయోనిధిం పశ్చిమమేత్య తత్తటే సరోవరం సందదృశుర్మనోహరం. తదా భవత్తీర్థమిదం సమాగతో తదా భవత్తీర్థమిదం సమాగతో భవో భవత్సేవకదర్శనాదృతः భవో భవత్సేవకదర్శనాదృతः ప్రకాశమాసాద్య పురः ప్రచేతసాः ప్రకాశమాసాద్య పురः ప్రచేతసాः ఉపాదిశద్భక్తతమస్తవస్తవం ఉపాదిశద్భక్తతమస్తవస్తవం తదా భవత్తీర్థమిదం సమాగతో భవో భవత్సేవకదర్శనాదృతः ప్రకాశమాసాద్య పురः ప్రచేతసాः ఉపాదిశద్భక్తతమస్తవస్తవం. స్తవం జపంతస్తమమీ జలాంతరే స్తవం జపంతస్తమమీ జలాంతరే భవంతమాసే విశతాయుతం సమాః భవంతమాసే విశతాయుతం సమాః భవత్సుఖాస్వాదరసాదమీష్వియాన్ భవత్సుఖాస్వాదరసాదమీష్వియాన్ భవత్సుఖాస్వాదరసాధమీష్వియాన్ బభూవ కాలో ధ్రువవన్న శీఘ్రత బభూవ కాలో ధ్రువవన్న శీఘ్రత స్తవం జపంతస్తమమీ జలాంతరే భవంతమాసే విశతాయుతం సమాః భవత్సుఖాస్వాదరసాధమీష్వియాన్ బభూవ కాలో ధ్రువవన్న శీఘ్రత. తపోభిరేషా మతిమాత్రవర్ధిభిः తపోభిరేషా మతిమాత్రవర్ధిభిः సయజ్ఞహింసా నిరతోపి పావితः సయజ్ఞహింసా నిరతోపి పావితः పితాపి తేషాం గృహయాత నారద పితాపి తేషాం గృహయాత నారద ప్రదర్శితాత్మా భవదాత్మతాం యయౌ ప్రదర్శితాత్మా భవదాత్మతాం యయౌ తపోభిరేషా మతిమాత్రవర్ధిభిः. स यज्ञहिंसानिरतोऽपि पावितः। पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ। कृपाबलेनैव पुरः प्रचेतसां कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः प्रकाशमागाः पतगेन्द्रवाहनः। विराजिचक्रादिवरायुधांसुभिः विराजिचक्रादिवरायुधांसुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः भुजाभिरष्टाभिरुदञ्चितद्युतिः। कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः। विराजिचक्रादिवरायुधांसुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः। प्रचेतसां तावदया च तामपि प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः त्वमेव कारुण्यभराद्वरानदाः। भवद्विचिन्तापि शिवाय देहिनां भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा भवत्वसौ रुद्रनुतिश्च कामदा। प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः। भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा। अवाप्य कान्तां तनयां महीरुहां अवाप्य कान्तां तनयां महीरुहां तयारमध्वं दशलक्षवत्सरीं तयारमध्वं दशलक्षवत्सरीं। सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यधेति न्यगदो मुदैव तान् प्रयास्यधेति न्यगदो मुदैव तान्। अवाप्य कान्तां तनयां महीरुहां तयारमध्वं दशलक्षवत्सरीं। सुतोक्षु दक्षो ननु तत्क्षणाच्च मां प्रयास्यधेति न्यगदो मुदैव तान्। ततस्स ते भूतलरोधिनस्तरून् ततस्स ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुणिनेव वारिताः क्रुधा दहन्तो द्रुहिणेन वारिताः। द्रुमैस्य दत्तां तनया ममाप्यतां द्रुमैस्य दत्तां तनया मवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे त्वदुक्तकालं सुखिनोभिरेमिरे। ततस्स ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः। द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे। अवाप्य दक्षं च सुतं कृताध्वराः अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया प्रचेतसो नारदलब्धया धिया। अवापुरानन्दपदं तथाविदः अवापुरानन्दपदं तथाविदः। त्वमीशवासालयनाथ पाहि मां त्वमीशवासालयनाथ पाहि माम्। अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया। अवापुरानन्दपदं तथाविदः त्वमीशवातालयनाथ पाहि माम्। इति एकोनविंशदशकं समाप्तं। जय श्रीमन्नारायण। जय जय श्रीमन्नारायण।